श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीसुदर्शनसहस्रनामस्तोत्रम्। कैलासशिखरे रम्ये मुक्तामाणिक्यमण्डपे रत्नसिंहासनासीनं प्रमत्तैः परिवारितं भर्तारं सर्वधर्मज्ञं पार्वती परमेश्वरं बद्धाञ्जलिपुटा भूत्वा पप्रच्छ विनयान्विता। पार्वत्युवाच यत्त्वयोक्तं जगन्नाथ सुभृशं क्षेममिच्छतां सौदर्शनं ऋते शास्त्रं नास्ति चान्यदिति प्रभो। तत्र काचित् विवक्षास्ति तमर्थं प्रतिमे प्रभो। एवमुक्तस्तव अहिर्बुध्न्यः पार्वतीं प्रत्युवाच ताम्। अहिर्बुध्न्य उवाच संशयो यदि ते तत्र तं ब्रूहि त्वं वरानने। इत्येवमुक्ता गिरिजा गिरीशेन महात्मना। पुनर्होवाच सर्वज्ञं ज्ञानमुद्राधरं पतिं। पार्वत्युवाच लोके सौदर्शनं मन्त्रं यन्त्रं तत्तत्प्रयोगवत् सर्वं विज्ञातुमभ्यत्र यथावत्समनुष्ठितुम् अतिवेळमशाक्तानां तन्मार्गं भृशमिच्छतां को मार्गः का गतिस्तेषां कार्यसिद्धिः कथं भवेत्। एतन्मे ब्रूहि लोकेश त्वदन्यः को वदेदमुम्। अहिर्बुध्न्य उवाच अहं ते कथयिष्यामि सर्वसिद्धिकरं शुभम् अनायासेन यज्जप्त्वा नरः सिद्धिमवाप्नुयात्। तच्च सौदर्शनं गुह्यं दिव्यं नाम सहस्रकं नियमात् पठतां नृणां चिन्तितार्थप्रदायकम्। अस्य श्रीसुदर्शनसहस्रनामस्तोत्रमहामन्त्रस्य अहिर्बुध्न्य भगवान् ऋषिः अनुष्टुप् छन्दः श्रीसुदर्शनपरमात्मा देवता स्रां बीजं ह्रीं शक्तिः श्रीं कीलकं मम समस्ताभीष्टसिद्ध्यर्थे श्रीसुदर्शनसहस्रनामजपे विनियोगः। ध्यानं शङ्खं चक्रं च चापं परशुमशिमिषुं शूलपाशाङ्कुशाग्निं बिभ्राणं वज्रकेटौ हलमुसलगदा कुन्तमद्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजनप्राणसंहारचक्रम्। ॐ श्रीचक्र श्रीकर श्रीशश श्रीविष्णु श्रीविभावनः श्रीमदान्त्यहर श्रीमान् श्रीवत्सकृतलक्षणः श्रीनिधि श्रीवरस्रग्वी श्रीलक्ष्मीकरपूजितः श्रीरतः श्रीविभुः सिन्धु कन्यापतिरदोक्षजः अच्युतश्चम्बुग्रीवः सहस्रारः सनातनः समर्चितो वेदमूर्तिः समतीतसुराग्रजः षट्कोणमध्यगो वीरः सर्वगोष्ठभुजप्रभुः चण्डवेगो भीमरवः शिपिविष्टार्चितो हरिः शाश्वतः सकलश्यामः श्यामलः शकटार्दनः दैत्यारिः शकटाक्षः शरबारिर्भक्तवश्यः शशाङ्को वामनो व्ययः वरूदीवारिजः लोचनो वसुधाधिपः वरेण्यो वाहनो नन्दश्चक्रपाणिर्गदाग्रजः गभीरो गोळवादीशो गदापाणिः सुलोचनः सहस्राक्षश्चतुर्बाहुः शङ्खचक्रगदाधरः भीषणो भीतिदो भद्रो भीमो भीष्टफलप्रदः भीमार्चितो भीमसेनो भानुवंशप्रकाशकः प्रह्लादवरदपाल। लोचनो लोकपूजितः। उत्तारमानदो मानी मानवाभीष्टसिद्धिदः। भक्तपालपापहारी फलदो दहनध्वजः। अरीशकनको दाता कामपालपुरातनः। अक्रूरक्रूरजनकः क्रूरदंशकुलाधिपः। क्रूरकर्मा क्रूररूपी क्रूरहारी कुशेशयः। मन्दरो मानिनीकान्तो मधुहा माधवप्रियः। सुप्रतप्तस्वर्णरूपी बाणासुरभुजान्तकृत्। धराधरो दानवारिर्धनुजेन्द्रारिपूजितः। भाग्यप्रदो महासत्त्वो विश्वात्मा विगतज्वरः। सुराचार्यार्चितो वश्यो वासुदेवो वसुप्रदः। वसुन्धरो वायुवेगो वराहो वरुणालयः। प्रणदार्तिहरश्रेष्ठः शरण्यपापनाशनः। भावको वारणाद्रीशो वैकुण्ठो वीतकल्मषः। वज्रदंष्ट्रो वज्रणको वायुरूपी निराश्रयः। निरीहो निःस्पृहो नित्यो नीतिज्ञो नीतिभावनः। निरूपो नारदनुतो नकुलाचलवासकृत्। नित्यानन्दो बृहद्भानुर्बृहतीशः पुरातनः। नीतीनामधिपो नन्दो नरकार्णवतारकः। अगाधो विरलो मर्त्यो ज्वालाकेशकगार्चितः। तरुणस्तनुकृत् रक्तः परमश्चित्तसम्भवः। चिन्त्यः सत्यनिधिः साग्रश्चिदानन्दः शिवप्रियः। शिंशुमारशतमकः शातकुम्भनिभप्रभः। भोक्तारुणेशो बलवान् बालग्रहनिवारकः। सर्वारिष्टप्रशमनो महाभयनिवारकः। बन्धुः सुबन्धुः सुप्रीतः सन्तुष्टः सुरसन्नुतः। बीजघोषो भगो भानुरमितार्चिरपाम्पतिः। सुयज्ञो ज्योतिषः शान्तो विरूपाक्षः सुरेश्वरः। वह्निप्राकारसंवीतो रत्नगर्भप्रभाकरः। सुशीलः सुभकः स्वक्षः सुमुखः सुखदः सुखी। महासुरशिरश्चेत्ता पाकशासनवन्दितः। शतमूर्तिः सहस्रारो हिरण्यज्योतिरव्ययः। मण्डलीमण्डलाकारश्चन्द्रसूर्याग्निलोचनः। प्रभञ्जनस्तीक्ष्णधारः प्रशान्तः शारदप्रियः। भक्षप्रियो बलिहरो लावण्यो लक्षणप्रियः। विमलो दुर्लभः सौम्यः सुलभो भीमविक्रमः। जितमन्युर्जितारादिर्महाक्षो भृगुपूजितः। तत्त्वरूपस्तत्त्ववेदी सर्वतत्त्वप्रतिष्ठितः। भावज्ञो बन्धुजनको दीनबन्धुः पुराणवित्। शास्त्रेशो निर्मदो नेता नरो नानासुरप्रियः। नाभिचक्रो नतामित्रो नदीशकरपूजितः। दमनः कालिकः कर्मी कान्तः कालार्दनः कविः। कमनीयाकृतिः कालः कमलासनसेवितः। कृपालुः कपिलः कामी कामिदार्थप्रदायकः। धर्मसेतुर्धर्मपालो धर्मी धर्ममयः परः। दातानन्दमयो दिव्यो ब्रह्मरूपी प्रकाशकृत्। सर्वयज्ञमयो यज्ञो यज्ञभुग् यज्ञभावनः। ज्वालाजिह्वशिखामौलिः सुरकार्यप्रवर्तकः। कलाधरः सुरारिघ्नः कोपः कालरूपधृत्। वह्निध्वजो वह्निसखो वञ्जुलद्रुममूलकः। दक्षः दानकारी च नरो नारायणप्रियः। दैत्यदण्डधरो दान्तः शुभ्राङ्गः शुभदायकः। लोहिताक्षो महारौद्रो मायारूपधरः खगः। उन्नतो भानुजः साङ्को महाचक्रपराक्रमी। अग्निशोऽग्निमयस्त्वग्निलोचनोऽग्निसमप्रभः। अग्निवानग्निरसनो युद्धसेवी रविप्रियः। आश्रितागौकविध्वंसी नित्यानन्दप्रदायकः। असुरघ्नो महाबाहुर्भीमकर्माशुभप्रदः। शशाङ्कप्रणवाधारः समस्ताशीविशापहः। अर्को विदर्को विमलो बिलगो बादरायणः। बधिरग्नः शक्रवालः षट्कोणान्तर्गतः शिखी। दृढधन्वा षोडशाक्षो दीर्घबाहुर्धरीमुखः। प्रसन्नो वामजनको निम्नो नीतिकरः शुचिः। नरभेदी सिंहरूपी पुराधीशः पुरन्दरः। रविस्तुतो यूतपालो यूतपारिः सताङ्गतिः। हृषीकेशो द्वित्रिमूर्तिर्द्विरष्टायुधभृत्वरः। दिवाकरो निशानाथो दिलीपार्चितविग्रहः। धन्वन्तरिः श्यामलारिर्भक्तशोकविनाशकः। रिपुप्राणहरो जेता शूरश्चातुर्यविग्रहः। विधाता सच्चिदानन्दः सर्वदुष्टनिवारकः। उल्को महोल्को रक्तोल्कः सहस्रोल्कः शदार्चितः। बुद्धो बौद्धहरो बौद्ध जनमोहो बुधाश्रयः। पूर्णबोधः पूर्णरूपः पूर्णकामो महाद्युतिः। पूर्णमन्त्रपूर्णगात्रः पूर्णषाड्गुण्यविग्रहः। पूर्णनेमि पूर्णनाभिः पूर्णाशी पूर्णमानसः। पूर्णसारः पूर्णशक्तिर्रङ्गसेवीरणप्रियः। पूरिताशोरिष्टतादिः पूर्णार्थः पूर्णभूषणः। पद्मगर्भः पारिजातः परामित्रशराकृतिः। भूभृत् वपुः पुण्यमूर्तिर्भूभृतां पतिराशुगः। भाग्योदयो भक्तवश्यो गिरिजावल्लभप्रियः। गविष्टो गजमानी च गमनागमनप्रियः। ब्रह्मचारी बन्धुमानी सुप्रतीकस्त्रिविक्रमः। शङ्काराभीष्टदो भव्यः साचिव्यः सव्यलक्षणः। महाहंसः सुखकरो नाभागतनयार्चितः। कोटिसूर्यप्रभो दीप्तिर्विद्युत्कोटिसमप्रभः। वज्रकल्पो वज्रसारो वज्रनिर्घातनिस्वनः। गिरीशमानदो मान्यो नारायणकरालयः। अनिरुद्धः परामर्षि उपेन्द्रः पूर्णविग्रहः। आयुधेशः शमनः शतसैनिकः। सर्वासुरवधोत्युक्तः सूर्यदुर्मानभेदकः। राहुविप्लोषकारी च काशीनगरदाहकः। पीयूषांशुः परञ्ज्योतिः सम्पूर्णः क्रतुभुक्प्रियः। मान्धातृवरदः शुद्धो हरसेव्यः शचीष्टदः। सहिष्णुः फलभुक्वीरो लोकभृल्लोकनायकः। दुर्वासमुनिदर्भग्नो जयदो विजयप्रियः। सुराधीशो सुराराधिर्गोविन्दकरभूषणः। रतरूपी रताधीशः कालचक्रकृपानिधिः। चक्ररूपधरो विष्णुः स्थूलः सूक्ष्मशिखिप्रभः। शरणागतसन्त्राता वेताळारिर्महाबलः ज्ञानदो वाक्पतिर्मानी महावेगो महामणिः विद्युत्केशो विहारेश पद्मयोनिश्चतुर्भुजः कामात्मा कामदः कामी कालनेमिशिरोहरः शुभ्रशुचिः शुभाननः वृषकायो वृषारातिर्वृषभेन्द्रः सुपूजितः विश्वम्बरो वीतिहोत्रो वीर्यो विश्वजनप्रियः विश्वकृत् विश्वपो विश्वहर्ता साहसकर्मकृत् बाणबाहुहरो ज्योतिः परात्मा शोकनाशनः विमलाधिपतिः पुण्यो ज्ञाता ज्ञेयप्रकाशकः म्लेच्छप्रहारी दुष्टघ्नः सूर्यमण्डलमध्यकः दिगम्बरो वृषाद्रीशो विविधायुधरूपकः सत्त्ववान् सत्यवागीशः सत्यधर्मपरायणः रुद्रप्रीतिकरो रुद्र वरदो ऋग्विभेदकः नारायणो नग्रभेदी गजेन्द्रपरिमोक्षकः धर्मप्रियः षडाधारो वेदात्मा गुणसागरः गदामित्रपृथुभुजो रसातलविभेदकः तमोवैरिमहातेजो महाराजो महातपाः समस्तारिहरः शान्तः क्रूरो योगेश्वरेश्वरः स्थविरस्वर्णवर्णाङ्गः शत्रुसैन्यविनाशकृत् प्रज्ञो विश्वतनुत्राता श्रुतिस्मृतिमयः कृती व्यक्ताव्यक्तस्वरूपों स कालचक्रकलानिधिः महाद्युतिरमेयात्मा वज्रनेमिप्रभानिधिः महास्फुलिङ्गधारार्चिर्महायुद्धकृदच्युतः कृतज्ञः सहनो वाग्मी ज्वालामालाविभूषकः चतुर्मुखतनुश्रीमान् भ्राजिष्णुर्भक्तवत्सलः चतुर्युगमनश्चक्री चतुर्वर्गप्रदायकः विचित्रमाल्याभरणस्तीक्ष्णधारः सुरार्चितः युगकृत् युगपालश्च युगसन्धिर्युगान्तकृत् सुतीक्ष्णारगणो गम्यो बलिध्वंसी त्रिलोकपः त्रिनेत्रस्त्रिजगत्वन्द्यस्त्रिणीकृतमहासुरः त्रिकालज्ञस्त्रिलोकज्ञस्त्रिनाभिस्त्रिजगत्प्रभुः सर्वमन्त्रमयो मन्त्रः सर्वशत्रुनिबर्हणः सर्वगः सर्ववित् सौम्यः सर्वलोकहितङ्करः आदिमूलः सद्गुणाढ्यो वरेण्यस्त्रिगुणात्मकः ध्यानगम्यः कल्मषघ्नः कलिगर्वप्रभेदकः कमनीयतनुत्राणः कुण्डलीमण्डिताननः सुकुण्डीकृतचण्डेशः सुसन्त्रस्तः षडाननः विषादीकृतविघ्नेशो विगदानन्दनन्दितः मतितप्रमतव्यूहप्रणतप्रमदाधिपः प्राणभिक्षाप्रदो नन्दो लोकसाक्षी महास्वनः मेधावी शाश्वतो क्रूरकर्मापराजितः अरिदृष्टो प्रमेयात्मा सुन्दरः शत्रुतापनः योगयोगीश्वराधीशो भक्ताभीष्टप्रपूरकः सर्वकामप्रदो चिन्त्यः शुभाङ्गः कुलवर्धनः निर्विकारोऽनन्तरूपो नरनारायणप्रियः मन्त्रयन्त्रस्वरूपात्मा परमन्त्रप्रभेदकः भूतवेताळविध्वंसी चण्डकूष्माण्डखण्डनः शकलीकृतमारीचो भैरवग्रहभेदकः चूर्णीकृतमहाभूतः कबलीकृतदुर्ग्रहः सुदुर्ग्रहो जम्बभेदी शूचिमुखनिषूदनः वृकोदरबलोद्धर्ता पुरन्दरबलानुगः अप्रमेयबलस्वामी भक्तप्रीतिविवर्धनः महाभूतेश्वरः शूरो नित्यशारदविग्रहः धर्माध्यक्षो विधर्मघ्नः। सुधर्मस्थापकः शिवः। विधूमज्ज्वलनो भानुर्भानुमान् भास्वतां पतिः। जगन्मोहनपाटीरः भद्रवशोदकः। कुलिशावरणो ज्वाला मृतः सौभाग्यवर्धनः। गृहप्रध्वंसकः स्वात्मरक्षको धारणात्मकः। सन्तापनो वज्रसारः सुमेधामृतसागरः। सन्तानपञ्जरो बाण ताटङ्को वज्रमालिकः। मेखलाग्निशिखो वज्र बञ्जरः सशुराङ्कुशः। सर्वरोगप्रशमनो गान्धर्वविशिखाकृतिः। प्रमोहमण्डलो भूतग्रहशृङ्खलकर्मकृत्। कलावृतो महाशङ्कु धारणशल्यचन्द्रिकः। चेतनोत्तारकशल्य क्षुद्रोन्मूलनतत्परः। बन्धनावरणशल्य कृन्तनो वज्रकीलकः। प्रतीकबन्धनो ज्वाला मण्डलशस्त्रधारकः। इन्द्राक्षीमालिककृत्या दण्डश्चित्तप्रभेदकः। गृहवागुरिकः सर्वबन्धनो वज्रभेदकः। लघुसन्तानसङ्कल्पो बद्धग्रहविमोचनः। मौलिकाञ्चनसन्दाता विपक्षमदभेदकः। दिग्बन्धनकरशूचि मुखाग्निश्चित्तबन्धकः। चोराग्निमण्डलाकारपरकङ्कालमर्दनः। तान्त्रिकशत्रुवंशघ्नो नानानिगलमोचकः। समस्तलोकसारङ्गः सुमहाविषदूषणः। सुमहामेरुकोदण्डः सर्ववश्यकरेश्वरः। निखिलाकर्षणपटुः सर्वसम्मोहकर्मकृत्। संस्तम्भनकरः सर्वभूतोच्चाटनतत्परः। यक्षरक्षोगणध्वंसी महाकृत्या प्रदाहकः। अहितामयकारी च द्विषण्मारणकारकः। एकायनगदामित्र विद्वेषणपरायणः। सर्वार्थसिद्धिदो दाता विधाता विश्वपालकः। विरूपाक्षो महावक्षो वरिष्ठो माधवप्रियः। अमित्रकर्षणशान्तप्रशान्तप्रणतार्तिः। रमणीयो रणोत्साहो रक्ताक्षो रणपण्डितः। रणान्तकृद् रताकारो रताङ्गो रविपूजितः। वीरः विविधाकारो वरुणाराधितो वशी। सर्वशत्रुवदाकाङ्क्षी शक्तिमान् भक्तमानदः। सर्वलोकधरपुण्यपुरुषः पुरुषोत्तमः। पुराणपुण्डरीकाक्षः परकर्मप्रभेदकः। वीरासनगतो वर्मी सर्वाधारो निरङ्कुशः। जगत्रक्षो जगन्मूर्तिर्जगदानन्दवर्धनः। शारदशकटारादिः शङ्करः विरक्तो रक्तवर्णाढ्यो रामसायकरूपभृत्। महावराहदंष्ट्रात्मा नृसिंह नकरात्मकः। समदृङ्मोक्षदो वन्द्यो विहारी वीतकल्मषः। गम्भीरो गर्भगो गोप्ता गभस्ति गुह्यको गुरुः। श्रीधर श्रीरतश्रान्तः शत्रुघ्नः शत्रुगोचरः। पुराणो विततो वीरः पवित्रशरणाह्वयः। महावीरो महावीर्यो महाबलपराक्रमः। सुविग्रहो विग्रहघ्नः सुमानीमानदायकः। मायी मायापहो मन्त्री मान्यो मानविवर्धनः। शत्रुसंहारकः शूरः शुक्रारिः शङ्करार्चितः। सर्वाधारः परञ्ज्योतिः प्राणप्राणभृदच्युतः। चन्द्रदामा प्रतिद्वन्द्वः परमात्मा सुदुर्गमः। विशुद्धात्मा महातेजा पुण्यश्लोकपुराणवित्। समस्तजगदाधारो विजेता विक्रमक्रमः। आदिदेवो ध्रुवो दृश्यः सात्विकप्रीतिवर्धनः। सर्वलोकाश्रयः सेव्यः सर्वात्मा वंशवर्धनः। दुरादर्शप्रकाशात्मा सर्वदृक् सर्ववित्समः। सद्गतिः सत्त्वसम्पन्नो नित्यः सङ्कल्पकल्पकः। वर्णी वाचस्पतिर्वाग्मी महाशक्तिः कलानिधिः। अन्तरिक्षगतिः कल्यः कलिकालुष्यमोचनः। सत्यधर्मप्रसन्नात्मा प्रकृष्टो व्योमवाहनः। क्षितदारशिखी रौद्रो भद्रो रुद्रसुपूजितः। दरीमुखारिर्जम्बग्नो वीरः वासवप्रियः। दुस्तरः सुदुरारोहो दुर्ज्ञेयो दुष्टनिग्रहः। भूतावासो भूतहन्ता भूतेशो भूतभावनः। भावज्ञो भवरोगज्ञो मनोवेगी महाभुजः। सर्वदेवमयकान्तः स्मृतिमान् सर्वपावनः। नीतिमान् सर्वजित् सौम्यो महर्षिरपराजितः। रुद्राम्बरीशवरदो जितमायः पुरातनः। अध्यात्मनिलयो भोक्ता सम्पूर्णः सर्वकामदः। सत्योक्षरो गभीरात्मा विश्वभर्ता मरीचिमान्। निरञ्जनो जितप्रांशुरग्निगर्भोऽग्निगोचरः। सर्वजित्सम्भवो विष्णुपूज्यो मन्त्रविदक्रियः। शतावर्तः कलानाथः कालः कालमयो हरिः। अरूपो रूपसम्पन्नो विश्वरूपो विरूपकृत्। स्वाम्यात्मा समरश्लोकी सुव्रतो विजयान्वितः। चण्डग्नश्चण्डकिरणश्चतुरश्चारणप्रियः। पुण्यकीर्तिपरामर्षि नृसिंहो नाभिमध्यकः। यज्ञात्मा यज्ञसङ्कल्पो यज्ञकेतुर्महेश्वरः। जितारिर्यज्ञनिलयः शरण्यशकटाकृतिः। उत्तमोऽनुत्तमोऽनङ्गः साङ्गः सर्वाङ्गशोभनः। कालाग्निः कालनेमिघ्नः कामी कारुण्यसागरः। रमानन्दकरो रामो रजनीशान्तरस्थितः। संवर्तः समरान्वेषी द्विषत्प्राणपरिग्रहः। महाभिमानी सन्दाता सर्वाधीशो महागुरुः। सिद्धः सर्वजगत्योनिः सिद्धार्थः सर्वसिद्धिदः। चतुर्वेदमयः शास्ता सर्वशास्त्रविशारदः। तिरस्कृतार्कतेजस्को भास्कराराधितः शुभः। व्यापी विश्वम्भरो व्यग्रः स्वयं ज्योतिरनन्तकृत्। जयशीलो जयाकाङ्क्षी जातवेदा जयप्रदः। कविः कल्याणदः काम्यो मोक्षदो मोहनाकृतिः। कुङ्कुमारुणसर्वाङ्गः कमलाक्षः कवीश्वरः। सुविक्रमो निष्कळङ्को विश्वक्सेनो विहारकृत्। कदम्बासुरविध्वंसी केतनग्रहदाहकः। जुगुप्सग्नस्तीक्ष्णधारो वैकुण्ठभुजवासकृत्। सारज्ञः करुणामूर्तिर्वैष्णवो विष्णुभक्तिदः। सुकृतज्ञो महोधारो दुष्कृतज्ञः सुविग्रहः। सर्वाभीष्टप्रदो नन्दो नित्यानन्दगुणाकरः। चक्रीकुन्तधरः खड्गी परश्वतधरोऽग्निभृत्। धृताङ्कुशो दण्डधरः शक्तिहस्तः सुशङ्कभृत्। धन्वी धृतमहाबाहो हली मुसलभूषणः। गदायुधधरो वज्री महाशूललसद्भुजः। समस्तायुधसम्पूर्णः सुदर्शनमहाप्रभुः। फलश्रुतिः। इति सौदर्शनं दिव्यं गुह्यं नाम सहस्रकं सर्वसिद्धिकरं सर्वयन्त्रमन्त्रात्मकं परम्। एतन्नाम सहस्रं तु नियमात् यः पठेत् सुधीः शृणोति वा श्रावयति तस्य सिद्धिकरस्थिता। दैत्यानां देवशत्रूणां दुर्जनानां महौजसां विनाशार्थमिदं देवि हरेरासादितं मया। शत्रुसंहारकमिदं सर्वदा जयवर्धनं जलशैलमहारण्य दुर्गमेषु महापदि। भयङ्करेषु चापत्सु सम्प्राप्तेषु महत्सु च यः सकृत् पठनं कुर्यात् तस्य नैव भवेद्भयं। ब्रह्मज्ञश्च पशुघ्नश्च माता पितृविनिन्दकः देवानां दूषकश्चापि गुरुतल्पगतोऽपि वा। जप्त्वा सकृदिमं स्तोत्रं मुच्यते सर्वकिल्बिषैः। तिष्ठन् गच्छन् स्वपन् भुञ्जन् जाग्रन्नपि हसन्नपि। आदयो व्याधयः सर्वे रोगारोगादिदेवताः शीघ्रं नश्यन्ति ते सर्वे पठनादस्य वै नृणां। बहूनात्र किमुक्तेन जप्त्वेदं मन्त्रपुष्कलं यत्र मर्त्यश्चरेत्तत्र रक्षति श्रीसुदर्शनः। इति श्री विहगेश्वरसंहितायाम् उत्तरकाण्डे श्री उमामहेश्वरसंवादे मन्त्रविधाने श्रीसुदर्शनसहस्रनामस्तोत्रं सम्पूर्णम्।